नियतिकृत नियम रहितां ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। काव्यप्रकाशे दशमोल्लासे ये अर्थालंकाराः प्रतिपादिताः सन्ति तेषां प्रतिपादनम् इदानीं भवति। पूर्वं परिकरः अलंकारः विचारितः। अद्य व्याजोक्तेः अलंकारस्य प्रसंगः वर्तते। व्याजोक्तेः अलंकारस्य लक्षणम् एवं वर्तते। व्याजोक्तिः छद्मनोद्भिन्न वस्तुरूप निगूहनम्। सोऽलंकारः व्याजोक्तिः उच्यते। व्याजेन उक्तिः व्याजोक्तिः। व्याजेन मिशेन केनचित् व्याजेन उक्तिः यत् उक्तिः व्याजोक्तिः इति व्याजोक्ति शब्दस्य अर्थः वर्तते। उद्भिन्न वस्तु स्वरूप निगूहनम्। उद्भिन्नं केनचित् कारणेन प्रकाशितम् अन्यैः विदितं यत् वस्तु भवति। यह कश्चन पदार्थः भवति। तस्य रूपस्य स्वरूपस्य निगूहनम् गोपनम् प्रच्छादनम् व्याजोक्तिः उच्यते। कश्चन रहस्यभूतः पदार्थः केनचित् कारणेन प्रकाशितः भवति अन्येन ज्ञातः भवति। तो अन्यः तं प्रकाशितम् अर्थं यथावत् न जानीयात् एतदर्थं केनचित् अन्येन कारणेन व्याजेन तस्य स्वरूपस्य निगूहनं प्रच्छादनं गोपनं यत् वर्तते सा व्याजोक्तिः। निगूहनं भवति छद्मना केनचित् व्याजेन कपटेन। तो छद्मना एवं वक्तुं शक्यते उद्भिन्नस्य प्रकाशितस्य स्फुटतां प्राप्तस्य वस्तुस्वरूपस्य पदार्थस्वरूपस्य निगूहनम् आच्छादनम्। कथम आच्छादनम्? तो छद्मना आच्छादनम् केनचित् व्याजेन आच्छादनम् व्याजोक्तिः उच्यते। वृत्तौ लिख्यते निगूढ़म अपि वस्तुनः रूपम
कथमपि प्रभिन्नम वस्तुनः यत् स्वरूपम पदार्थस्य यत् स्वरूपम निगूढ़ं पूर्वं भवति अन्येन अज्ञातं भवति किंतु अन्येन अज्ञातं सदपि केनचित् कारणेन पुनः ज्ञातं भवति पुनश्च ज्ञातस्य तस्य पदार्थस्य निगूहनम् आच्छादनं व्याजोक्तिः उच्यते। तो निगूढ़म अपि वस्तुनः रूपम कथमपि प्रभिन्नं प्रकर्षेण प्रकटितं भवति पुनश्च केनापि व्यपदेशेन केनापि व्याजेन यत् अपहनूयते यत् गोप्यते सा गोपनं यत् वर्तते सा वर्तते व्याजोक्तिः। निगूढ़स्य केनचित् कारणेन प्रकटीभूतस्य ज्ञातस्य पदार्थस्य केनचित् अन्येन व्याजेन अन्येन व्याजभूतेन पदार्थेन यह अपहनवः वर्तते यत् प्रच्छादनं वर्तते निगूहनं वर्तते सा व्याजोक्तिः। अत्र प्रश्नः भवति यह उद्भिन्नः सर्वैः ज्ञातः पदार्थः भवति तस्य सर्वैः ज्ञातस्य पदार्थस्य यत्र निषेधः स्यात् पुनश्च अन्यस्य अप्रस्तुतस्य पदार्थस्य कथनं स्यात् तत्र अपहनुतिः अलङ्कारः भवति। यथा आकाशः अस्ति आकाशः सर्वैः ज्ञातः वर्तते तस्य निषेधः क्रियते कि नेदं नभः इदं नभः नास्ति तर्हि किं वर्तते अम्बुराशिः अस्ति समुद्रः अस्ति। अत्र उद्भिन्नस्य सर्वैः ज्ञातस्य आकाशस्य अयम् आकाशः नास्ति इति निषेधः वर्तते। पुनश्च अप्रस्तुतस्य अम्बुराशेः समुद्रस्य तत्र कथनं वर्तते। एवं समुद्रेण आकाशस्य तत्र कथनं निगूहनम् अस्ति। तो समुद्रेण आकाशस्य निगूहनम् अस्ति तत्र अपहनुतिः मन्यते। अत्रापि उच्यते
यत उद्भिन्नं वर्तते वस्तु उद्भिन्नः यः वर्तते पदार्थः प्रकटितः तस्य निगूहनं व्याजोक्तिः अस्ति। अतः शंका भवति व्याजोक्तेः अपहनुतेश्च कः भेदः स्यात्। अस्य प्रश्नस्य उत्तरं वृत्तौ दीयते। न च एषा अपहनुतिः एषा या वर्तते व्याजोक्तिः सा अपहनुतिः नास्ति। कथम? यद्यपि द्वयोः अलङ्कारयोः उद्भिन्नस्य वस्तुनः निगूहनं भवति, किन्तु यत्र पूर्वं प्रसिद्धः उद्भिन्नः यः पदार्थः वर्तते पुनश्च अन्यः यः पदार्थः भवति व्याजभूतः येन गोपनं भवति, तो अनयोः द्वयोः पदार्थयोः यदि सादृश्यं भवति तर्हि अपहनुतिः स्वीक्रियते। अपहनुतिः ही सादृश्यमूलकः अलङ्कारः वर्तते। यथा इदं नभः नास्ति, यद्यपि नभः सर्वैः ज्ञातं पूर्वं, तथापि उच्यते इदं नभः नास्ति। तर्हि किं वर्तते? तो अम्बुराशिः अस्ति। तो अम्बुराशि रूपेण पदार्थेन अत्र उद्भिन्नस्य नभोरूपस्य पदार्थस्य निगूहनम् अस्ति, किन्तु यः नभः पदार्थः आकाशः वर्तते यश्च अम्बुराशिः अस्ति। तो अनयोः अत्र अपहनुतौ सादृश्यं भवति। आकाशः यथा दुरवगाहः अवगाढुं न शक्यः, अनन्तः विशालः, तथा समुद्रोऽपि भवति। अतः दुरवगाढत्वादिना धर्मेण गोप्यमानस्य आकाशस्य एवं च गोपकस्य आच्छादकस्य समुद्रस्य सादृश्यं वर्तते। अत्र वर्णनीयः भवति आकाशः सोऽस्ति प्रकृतः प्रस्तुतः, अप्रस्तुतः वर्तते समुद्रः अम्बुराशिः। तर्हि प्रकृतस्य आकाशस्य अप्रकृतस्य समुद्रस्य च अत्र साम्यम् अस्ति। अतः तत्र वर्तते अपहनुतिः अलङ्कारः। किन्तु अत्र व्याजोक्तौ गोप्यमानस्य उद्भिन्नस्य प्रस्तुतस्य पदार्थस्य एवं गोपकस्य
आच्छादकस्य अप्रस्तुतस्य पदार्थस्य मध्ये साम्यं न भवति। साम्यस्य विवक्षा नास्ति, साम्यं नास्ति। तदेव उच्यते न च एषा अपहनुतिः। प्रकृता प्रकृतो भयनिष्ठस्य साम्यस्य इह असंभवात्। प्रकृत पदार्थे अप्रकृत पदार्थे च विद्यमानं यद् भवति साम्यं तस्य साम्यस्य इह व्याजोक्तौ अस्मिन् व्याजोक्त्यलङ्कारे असंभवः भवति। अर्थात् साम्यं अत्र विवक्षितं न भवति। किंच यत्र अपहनवस्य आच्छादनस्य प्राधान्यं भवति एवं तस्य प्राधान्ये सति साम्याभावे च सति व्याजोक्ति अलंकारः भवति। अयं विषयः अधिकं स्फुटः भविष्यति यदा अस्य उदाहरणं व्याजोक्तेः अलंकारस्य उदाहरणं पूर्वं ज्ञायते। तर्हि पूर्वम् उदाहरणं पश्यामः। उदाहरणम् अस्ति शैलेन्द्र प्रतिपाद्यमान गिरिजा हस्तोपगूढ़ोल्लसद् रोमांचादि विसंस्थूलाखिल विधि व्यासंग भंगाकुलः हासैत्यं तु हिनाचलस्य करयोरित्यूचिवान् सस्मितं शैलान्तःपुरमातृमण्डलगणैर्दृष्टोऽवताद् वः शिवः। अत्र शिवस्य पार्वत्याश्च विवाहस्य प्रसंगः वर्तते। यदा हिमालयः पार्वत्याः हस्तं शिवस्य हस्ते दत्तवान् तदा पार्वत्याः करस्य स्पर्शेन हस्तस्य स्पर्शेन भगवती भवे शिवे रतिः उत्पन्ना, रत्याख्यः भावः उत्पन्नः। तेन रत्याख्येन भावेन रोमाञ्चः अभवत्। भगवतः शरीरे हस्ते यावन्ति रोमाणि आसन् तानि रोमाणि उत्थितानि अभूवन्। भगवान् भवः रोमाञ्चितः जातः। तं रोमाञ्चं तत्रत्याः जनाः अपश्यन्। यथा हिमालयस्य याः राज्ञः आसन्, हिमालयस्य पत्न्यः आसन्, ताः
भगवतः भवस्य रोमाञ्चं दृष्टवत्यः एवं ब्राह्मी प्रभृतयः मातरः अपि तत्र विवाहे समागताः आसन् ताः अपि भगवतः भवस्य रोमाञ्चं दृष्टवत्यः। तदनन्तरं ताः सर्वाः सस्मिताः जाताः स्मितम् अकुर्वन् एवं स्मितं कृत्वा पुनः ताभिः स भगवान् भवः दृष्टः। तर्हि भगवता शिवेन विचारितम् अरे एताभिः अहम् उपहसितः मम जगति प्रसिद्धिः अस्ति कि अहं कामजयी अस्मि योगेश्वरः अस्मि अतः मयि स्त्रियं प्रति एतादृशी रतिः न समीचीना किन्तु एताः सर्वाः ज्ञातवत्यः यत् मम योग भंगः जातः मयि पार्वती विषया रतिः इदानीं जाता। भगवती भवे निगूढ़ा या पार्वती विषया रतिः सा रतिः रोमांचेन प्रकटिता या निगूढ़ा रतिः निगूढ़ं यत रतिरूपं वस्तु तत् रोमांचवशात् प्रकटीभूतम्। तदा भगवता उक्तं हा शैत्यं तुहिनाचलस्य कि नहीं तुहिनाचलस्य हिमालयस्य हस्ते हस्तस्पर्शेन शैत्यं जातम् यतो हि हिमस्य आलयः सः तस्य करस्य शैत्यं प्रसिद्ध्यं तो शीतस्य करस्य स्पर्शेन अहं पीडितः अस्मि हा शैत्यं शैत्यं प्रति शोच्यत्वं भगवता प्रकटी क्रियते एवं भगवता उक्तम्। रोमांचः यः भवति स रतिभावेनापि उत्पद्यते शैत्येनापि उत्पद्यते। एवं रोमांचे रतिजन्यत्वम् अपि वर्तते एवं शैत्यजन्यत्वम् अपि वर्तते। रोमांचे रति हेतुकत्वम् अस्ति शैत्य हेतुकत्वम् अपि वर्तते। अत्र भगवता पार्वती विषय रतौ यत् पार्वती विषयक रति जन्यत्वम् यत् रोमांचे आसीत् तस्मिन् रोमांचे शैत्यजन्यत्वं प्रतिपादितम्। अर्थात मामकीनः अयं रोमांचः हिमालय करस्पर्श जन्य शैत्य जनितः वर्तते न तु रतिभाव जनितः वर्तते इति भगवान् एवं उक्त्वा ताः ज्ञापयितुम् इच्छति। पद्यं वर्तते शिवः वः अवतात् शिवः युष्मान् पातु। कीदृशः शिवः तर्हि उच्यते
शैलेन्द्र प्रतिपाद्यमान गिरिजा हस्तोपगूढ़ोल्लसद् रोमांचादि विसंशुलाखिल विधि व्यासंग भंगाकुलः। एतावान् यह वर्तते पूर्वार्धः। स शिवस्य विशेषणं वर्तते। कीदृशः शिवः? तो शैलेन्द्रेण हिमालयेन, पर्वतराजेन हिमालयेन प्रतिपाद्यमाना विवाह काले दीयमाना जा वर्तते गिरिजा। गिरौ जाता गिरिजा पार्वती। तस्याः गिरिजायाः पार्वत्याः यः वर्तते हस्तः करः। तस्य हस्तस्य करस्य यत् अभवत् उपगूढ़म् उपगूहनम्, करस्य संपर्कः संबंधः, तेन उपगूढ़ेन करस्पर संबंधेन उल्लसन्तः प्रादुर्भवन्तः ये सन्ति रोमांचादयः। आदि शब्देन अन्येपि सात्विका भावाः गृह्यन्ते। रोमांचादयः ये सन्ति तैः रोमांचादिभिः यः तैः रोमांचादिभिः विसंस्थूलः। विसंस्थूल शब्दस्य अत्र अर्थः वर्तते व्यग्रः। इतस्ततः विक्षिप्तः यः वर्तते विसंस्थूलः व्यग्रः हस्तः, तेन एवं च अखिल विधि व्यासंगस्य, अखिल विधि अखिलाः ये विवाह कालिकाः विधयः भवन्ति कर्मकाण्ड प्रसिद्धाः, तेषाम् अखिल विधीनां यः वर्तते व्यासंगः, विशेष रूपेण आसंगः संबंधः, तस्य भंगेन आकुलः। रोमांचादिभिः यः विसंस्थूलः जातः व्यग्रहस्तः जातः शिवः, तेन अखिल विधीनां विधिवत संपादने अखिल विधीनां यः यथोचित व्यासंगः वर्तते संबंधः, तस्य भंगः न भवेत् इति भंग चिन्तया यः आकुलः शिवः वर्तते। यत्र क्वचित् विवाह काले अक्षताः प्रक्षेप्तव्याः तत्र न प्रक्षिप्यन्ते, अन्यत्र प्रक्षिप्यन्ते यदि तदा विधेः भंगः भवति। तो रोमांचादिवशात् वैवाहिक कृत्य भंगेन यः आकुलः वर्तते शिवः। तदनन्तरं हा शैत्यं तुहिनाचलस्य, तुहिनाचलस्य हिमालयस्य शैत्यं शोचनीयं वर्तते। कस्य तो हिमाचलस्य करयोः, हिमाचलस्य हस्तयोः शैत्यं शोचनीयं वर्तते, अर्थात अधिकं वर्तते इति ऊचिवान् एवं उक्तवान् यः शिवः। पुनः
शिवः दृष्टः अवलोकितः कैः अवलोकितः तर्हि उच्यते शैलान्तःपुरमातृमण्डलगणैः। शैलस्य पर्वतस्य हिमालयस्य यत् अन्तःपुरं तत्रत्याः याः सन्ति महिलाः एवं अन्तःपुरस्य शैलान्तःपुरस्य एवं मातॄणां ब्राह्मी प्रभृतयः मातरः सन्ति तासां मातॄणां यत् वर्तते मंडलम, तो ब्राह्मी प्रभृति मातृमंडलम यदस्ति, तो शैलान्तः पुरस्य मातृमंडलस्य च गणैः पंक्तिभिः समूहैः दृष्टः। कथं दृष्टः? सस्मितं दृष्टः, स्मितेन सह दृष्टः, मंदहास्येन विलोकितः। यः शिवः स वह अवतात्। एवं नंदी प्रभृतयः शिवगणाः ये आसन् तेपि सस्मिताः जाताः, यतो हि अत्र तैः दृष्टं कि महायोगेश्वरे कामजयिनी शिवे पार्वती विषया रतिः जाता, अतएव सस्मितं तैः विलोकितः। किन्तु शैत्यं भवति, शैत्यं मया अनुभूयते हिमाचल करस्पर्शेन इति व्याजं विधाय स्वकीयः रतिभावः कथंचित् शिवेन आच्छादितः। अत्र भगवतः शिवस्य पार्वती विषया या वर्तते रतिः तत् निगूढ़ं वस्तु वर्तते। यतो हि भगवान् भवः स्वयमेव समुद्रादपि अधिकः गभीरः, अतः तदन्तःकरणगताः भावाः कैश्चिदपि ज्ञातुं न शक्याः। एवं निगूढ़म् अपि यत् वर्तते वस्तु शिवे पार्वती विषयक रति रूपम यद् वस्तु अत्र अस्ति तद् रति रूपम वस्तु तस्य अनुभाव रूपेण रोमांचादि सात्विक भावेन उद्भिन्नम। शैलान्तःपुर मंडलेन ब्राह्मी प्रभृति मातृमंडलगणेन नंद्यादिगणेन च सा निगूढ़ापि रतिः अनुमिता ज्ञाता। तो रोमांचः तत्र हेतुत्वेन कल्पितः। एतैः अनुमानं कृतं भगवान् शिवः अद्य पार्वती विषयक रतिमान् तज्जन्य
रोमांचादि सात्विक भाववत्वात् एवं भगवती शिवे पक्षे पार्वती विषया रतिः अत्र अनुमिता यत्र रोमांचादयः साधन भावं प्राप्ताः तर्हि भगवता शिवेन विचारितम् एतेषाम् एतत् यद् अनुमानं वर्तते सोऽनुमानाभासः भवतु वस्तुतः रोमांचादयः हि न वह्निना धूमवत् रत्या एव संबद्धाः सन्ति। रोमांचादयः हि शैत्येनापि जन्यन्ते अतः शैत्येनापि तेषां संबंधः वर्तते। अतः हा शैत्यं तु हिमाचलस्य इति कथयता भगवता ज्ञापितं यत् भवद्भिः यह रोमांचादि सात्विकः भावः मम हस्ते शरीरे वा दृष्टः तत्र शैत्यजन्यत्वं वर्तते न तु रतिजन्यत्वम् अस्ति। एवं रोमांचादौ शैत्यजन्यत्वम् अपि बोधयन् भगवान् रोमांचादि रूपं हेतुं साधारणानैकान्तिक हेत्वाभास रूपेण ज्ञापितवान्। अत्र व्याजोक्तेः लक्षणम् एवं संगच्छते अति निगूढ़ं वस्तु वर्तते पार्वती विषया भगवच्छिवनिष्ठा रतिः। सा रतिः या तस्याः स्वरूपं रोमांचादि रूपेण सात्विक भावेन उद्भिन्नं ज्ञातं तत्रत्याभिः स्त्रीभिः नंदी प्रभृतिभिश्च सर्वैः तद्वस्तु रतिरूपं वस्तु उद्भिन्नं ज्ञातम्। एवं उद्भिन्नस्य वस्तुनः शैत्य पदार्थः यः वर्तते एवं शैत्यरूपेण व्याजेन व्याजभूतेन शैत्यरूपेण पदार्थेन तत् उद्भिन्नं वस्तु अत्र गोपितम्। नायं रोमांचादिः रतिजन्यः अपितु शैत्यजन्यः वर्तते। यतो हि पाणिग्रहण समये यथा पार्वत्याः करस्य स्पर्शः तथैव हिमालयस्यापि करस्य स्पर्शः जातः। एवं शैत्यरूपेण व्याजेन अत्र उद्भिन्ना या वर्तते निगूढ़ा पार्वती विषया रतिः सा निगूहिता प्रच्छादिता गोपिता। एवं निगूढ़स्य पार्वती विषयक रतिरूप वस्तुनः शैत्य रूपेण
अपदेशेन व्यपदेशेन व्याजेन यत् निगूहनं यत्र कृतं अतः तत् निगूहनं शैत्यरूप व्याजस्य उक्त्या व्याजोक्ति उच्यते। शैत्यरूप व्याजस्य उक्ति यत्र अस्ति अस्मिन् अलंकारे अतः व्याजोक्ति वर्तते। अत्र गोप्यमानं वस्तु वर्तते पार्वती विषया रतिः उद्भिन्ना रतिः। गोपकः पदार्थः अस्ति शैत्यम। तो शैत्यम वस्तुतः यत्र अप्रस्तुतं वर्तते यतो हि शैत्यवशात् रोमांचः वस्तुतः तत्र न जातः। पार्वती करस्पर्शवशादेव जातः। यतो हि शिवं शैत्यं कथं बाधितुं प्रभवेत् यस्य नेत्रे स्वयं वह्निः स्थितः। तादृक् प्रभावं शिवं शैत्यं बाधितुं न प्रभवति। शैत्यं वस्तुतः तत्र व्याजभूतं वर्तते। तत् शैत्यम् अप्रकृतं वर्तते। भगवद विषया गोप्यमाना रतिः अत्र प्रस्तुता वर्तते, प्रकृता वर्तते। तर्रतेः शैत्यस्य च मध्ये अत्र साम्यं विवक्षितं नास्ति। एवं नास्ति रतिः शैत्यम् इव वर्तते। रतिशैत्ययोः हि समान धर्मत्वं साम्यं न क्वचित् प्रसिद्धम् अस्ति। यद्यपि पदार्थत्व रूप धर्मेण तु सर्वेषां पदार्थानां साम्यं भवति, किन्तु तादृक् साम्यं चमत्कारित्वेन न गृह्यते अति प्रसिद्धत्वात्। अत्र कविना पार्वती विषयक रतेः शैत्यस्य च अनयोः द्वयोः सादृश्यं विवक्षितं नास्ति। सादृश्यम् अस्ति एव नहि, सादृश्यस्य असंभवात्। अतः अत्र अपहनुतिः वर्तते इति न वक्तुं शक्यते। तदेव वृत्तौ प्रतिपादितं न च एषा अपहनुतिः प्रकृता प्रकृतो भयनिष्ठस्य साम्यस्य इह असंभवात्। एतदेव व्याजोक्तेः रहस्यं प्रतिपादयन् अग्रे वदति। अत्र पुलकवेपथु रोमांचादि इत्यत्र आदि शब्देन वेपथुः अपि गृहीतः वृत्तिकारमते। अन्येपि भावा ग्रहीतुं शक्यन्ते। पुलकः रोमांचः वर्तते, वेपथुः वर्तते शरीरकम्पः। भगवत्याः करस्य स्पर्शेन रोमांचः अपि जातः एवं रतेः अतिरेकेन आधिक्येन हस्ते शरीरे च कंपः अपि जातः भगवतः।
तो पुलकश्च वेपथुश्च पुलक वेपथु यो वस्तः तौ सात्विक रूपतया यत्र प्रसृतौ अर्थात रति भावेन जनितौ। पुनः सात्विक रूपतया प्रसृतौ अर्थात सात्विक भावः यः भवति स केनचित् स्थायी भावेन जन्यः भवति। अतः रति जन्यत्वम् अत्र पुलके वेपथौ च वर्तते। किंतु शैत्य कारणतया प्रकाशितत्वात् शैत्य कारणत्वेन पुलक वेपथु अत्र प्रकाशितौ। शैत्यजन्यत्वेन यत्र बोधितौ अतः अपलपितस्वरूपौ। अनयोः स्वरूपम् अपलपितम् निगूढ़म् अपलपितम् वर्तते प्रच्छादितम् वर्तते स्वरूपम् ययोः तौ अपलापः अयम् वर्तते। वस्तुतस्तु तत्र रतिभावजन्यत्वम् एव अस्ति। अत्र पुलक वेपथु सात्विक रूपतया प्रसृतौ शैत्य कारणतया प्रकाशितत्वात् अपलपित स्वरूपौ व्याजोक्तिं प्रयोजयतः। अत्र पुलके वेपथौ च स्वरूपतः अपलापः नास्ति। यतो हि पुलकस्य स्वरूपं कंपस्य स्वरूपं तु सर्वैः साक्षात्कृतम् एव। साक्षात्कृतस्य अपलापः वस्तुतः न संभवति। तो पुलक कंपौ वस्तुतः स्वरूपतः न पुलकत्वेन वेपथुत्वेन च न अपलपितौ अपितु तत्र अन्यः यः धर्मः वर्तते। वस्तुतः तत्र अस्ति रतिजन्यत्वम्। तो रतिजन्यत्वं वस्तुतः अपलपितम् शैत्यजन्यत्वं तत्र प्रतिपादितम्। अतः शैत्यजन्यत्वेनैव शैत्यजन्यत्वेनैव रतिजन्यत्वं तत्र अपलपितं वर्तते। तो पुलके वेपथौ च वस्तुतः यत् रतिजन्यत्वं वर्तते तत् रतिजन्यत्वम् अपलपितम्। अतः पुलक वेपथ्योः वेपथु पुलकयोः अपि स्वरूपस्य अपलापः अत्र उक्तः। एवं यत्र निगूढ़स्य अतिप्रच्छन्नस्य निगूढ़स्य वस्तुनः रूपं केनचित् अन्येन व्याजभूतेन पदार्थेन निगूह्यते आच्छाद्यते यत्र तत्र व्याजोक्ति नामकः अलङ्कारः ज्ञातव्यः भवति। व्याजोक्तेः अपहनुतेश्च भेदः वर्तते। अत्र प्रकृता प्रकृतयोः साम्यं न भवति। अपहनुतौ तु प्रकृता प्रकृतयोः साम्यं विवक्षितं भवति। यथा नेदं नभो मण्डलमम्बुराशिः इत्यादौ। एवं अनयोः अलङ्कारयोः
अत्र भेदः अस्ति। अतएव टीकाकारैः उक्तम् पार्वती विषयकरति भाव जन्य रोमांचकंपादेः हिमवत करस्पर्श निमित्तकत्व प्रतिपादनात् अत्र व्याजोक्तिः अस्ति। एवं अद्य व्याजोक्तिः अलङ्कारः यथामति विचारितः।